ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಇಂದು ವಟಸಾವಿತ್ರಿ ವ್ರತದ ದಿನ. ಈ ದಿನ ಪತಿಯ ದೀರ್ಘಾಯುಷ್ಯಕ್ಕಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ. ಈ ಮಂತ್ರವನ್ನು ಸಾವಿತ್ರಿ ದೇವಿಯೇ ಹೇಳಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀದೇವಿ ಭಾಗವತ ಮಹಾಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದಲ್ಲಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಪತಿಗೆ ದೀರ್ಘಾಯುಷ್ಯ ದೊರೆಯುತ್ತದೆ, ದೀರ್ಘ ಸುಮಂಗಲಿ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ, ಸುಖ ಸಂತೋಷ ಮತ್ತು ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಜೊತೆಗೆ ಗುಣವಾನ್ ಹಾಗೂ ರೂಪವಾನ್ ಸಂತಾನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸರ್ವ ಪಾಪ ಪರಿಹಾರವಾಗುತ್ತದೆ ಮತ್ತು ಯಮದೇವರ ಬಗ್ಗೆ ಇರುವ ಭಯವು ದೂರವಾಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಜಂತುಹುಳದ ಸಮಸ್ಯೆಯಿಂದ ಪರಿಹಾರಕ್ಕಾಗಿ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಪರಂಗಿ ಹಣ್ಣಿನ 20 ರಿಂದ 25 ಬೀಜಗಳನ್ನು ತೊಳೆದು ಅದನ್ನು ಕಲ್ಲು ಸಕ್ಕರೆಯ ಜೊತೆ ಮಿಕ್ಸ್ ಮಾಡಿ ಬಾಯಲ್ಲಿ ಹಾಕಿ ನುಂಗಿಬಿಡಿ. ಹೀಗೆ 4 ರಿಂದ 5 ದಿನಗಳ ಕಾಲ ಮಾಡಿದರೆ ಜಂತುಹುಳದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಯಮಧರ್ಮರಾಜಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪಾಪಿನಾಂ ಕ್ಲೇಶದೋ ಯಸ್ತಂ ಪುಣ್ಯಮಿತ್ರಂ ನಮಾಮ್ಯಹಂ. ಯಮಾತ್ ತಸ್ಯ ಭಯಂ ನಾಸ್ತಿ ಸರ್ವಪಾಪಾತ್ ಪ್ರಮುಚ್ಯತೆ.
पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते
पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते
पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते
पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते।